ಕಲ್ಯಾಣ ವಿಶ್ವದ ಕಲ್ಯಾಣ, ವೆಂಕಟೇಶ ಕಲ್ಯಾಣ ವಿಶ್ವದ ಕಲ್ಯಾಣ. नमो वेङ्कटेशाय। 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 विना वेङ्कटेशं ननाथो ननाथ सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। ಶ್ರೌತ ಸ್ಮಾರ್ತ ಆದಿಕಂ ಕರ್ಮ ನಿಖಿಲಂ ಯೇನ ಸೂತ್ರಿತಂ ತಸ್ಮೈ ಸಮಸ್ತ ವೇದಾರ್ಥ ವಿದೆ ವಿಖನಸೇನ್ ನಮಃ. ಶ್ರುತಿ ಸ್ಮೃತಿ నదీపూర్ణం శాస్త్ర కల్లోల సంకులం విష్ణుభక్తి ఉదకం శుద్ధం వందే శ్రీ విఖనోర్ణవం శుక్లాం వరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాగేత్ సర్వ విఘ్నోపశాంతకే యస్య ద్విరద వక్త్రాద్యాః పారిషద్యాః పరశతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రగే శ్రీ గోవింద గోవింద గోవింద. అద్య శ్రీ భగవతో మహాపురుషస్య శ్రీ విష్ణోరాజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణః ద్వితీయపరార్ధే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే శ్రీ ఆదివరాహ క్షేత్రే శ్రీ వెంకటాచలే కృష్ణా కావేర్యోః మధ్యప్రదేశే అస్మిన్ వర్తమానే వ్యావహారిక చాంద్రమానేన ప్రభవాదే షష్ఠే సంవత్సరానాం మధ్యే శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ మమ. భక్తులందరూ కూడా ముందుగా మీ యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. మీ నక్షత్రము, మీ రాశి, మీ నామధేయాన్ని స్మరించుకోండి. మీ ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు మనసులో స్మరించుకొని స్వామివారిని చక్కగా ప్రార్థన చేసుకోండి. గోత్రోద్భవస్య నామధేయస్య సహకుటుంబానాం క్షేమస్థైర్య విజయవీర్య అభయ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థ కామమోక్ష చతుర్విధ పురుషార్థ ఫలసిద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం శ్రీనివాస కరుణాకటాక్ష వీక్షణ పరిపూర్ణ ఫలసిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వకార్య అనుకూల్య సిద్ధ్యర్థం లోకక్షేమార్థం అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీభూమినీళా సమేతస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్య ఏతత్ శేషాచల నివాసినః శ్రీ శ్రీనివాసస్వామినః ప్రీత్యర్థం లోకకళ్యాణార్థం శ్రీ వైఖానస దివ్య భగవత్ శాస్త్రోక్త మార్గేణ కళ్యాణోత్సవం ఆచార్యముఖేన అహం కారయిష్యే సర్వం శ్రీనివాసార్పణమస్తు. सर्वविघ्नोपशान्तके यस्य द्वृतवक्त्राद्या पारिषद्या प्रश्यतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रगे श्रीलक्ष्मीवल्लभारम्भां विखनो मुनिमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां श्रौतस्मार्तादिकं कर्म निखिलं येन सूत्रितं तस्मै समस्तवेदार्थविदे विकनसे नमः। प्राणानागम्या पूर्वोक्तयवङ्गुणविशेषण विशिष्टायां अस्यां शुभतिथौ श्रीभगवदाज्ञया भगवत्कैङ्कर्यरूपं श्रीमन्नारायणप्रीत्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रीगपते पुरुषोत्तमस्य श्रीभौमनीलासमेतस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य एतत् शेषाचलनिवासिनः श्री श्रीनिवासस्वामिनः प्रीत्यर्थं लोककल्याणार्थं श्रीवैखानस भगवच्छास्त्रोक्तमार्गेण क्रियमाण वैवाहिक महोत्सवकर्मणि अस्मिन् दिने क्रियमाण अंकुरारोपण बीजावापन रक्षाबन्धन अग्निप्रतिष्ठा मांगल्य पूजा प्रधान प्रवेश राजहोमादि समस्त कर्मसु स्तण्डिल परिपरिस्तरणादि सर्वोपकरण द्रव्यशुद्ध्यर्थं वृद्ध्यर्थं शान्त्यर्थम् अभ्युदयार्थं च सद्भिर्महाजनैः सह सुपुण्याः कर्म करिष्यन् आदौ निर्विघ्नेन प्रसमाप्त्यर्थं विश्वक्सेनाराधनं करिष्ये तदङ्गकर्काराधनं करिष्ये। ओम धारासु सप्तसु समानशेष सरस्सरिस्य परिपूरितेषु अपो विगृह्णन् प्रतिपादयिष्ये गृणोमि दत्ताकं सिचरकं शर्मा। इदमा पश्चिमा शुभतमा शान्ता शान्ततमा शुभा शुभतमा पूता पूततमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः। अस्मिन् करके ओं एते शतं वृणगे सहस्रं यज्ञया पाशा वितता पुरुत्रा तेभ्यो न इन्द्रस्य वितोत विष्णुर्विश्वे देवा अमुञ्चन्तमृतस्वस्या। ओं भूर्भुवस्सवः वरुणमावाहयामि प्रचेतसमावाहयामि रक्ताम्बरधरमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः पुष्पेनासनं परिकल्पयामि वरुणाय नमः प्रणामं समर्पयामि प्रार्थनं समर्पयामि पाद्यमर्गमाचमर्यं समर्पयामि। एते स्नानप्लोतवस्त्रोत्तरीयाभरणोपवीतपुष्पगन्धोद्दीपाभ्यासं सर्वोपचाराः वरुणाय नमः भगवान् सर्वात्मकः प्रसन्ना वरदा भवन्तु। अस्मिन् कर्मणि निर्विघ्नेन परसमाप्त्यर्थं विश्वक्सेनाराधनं करिष्ये। ओं विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं सिंहासने समासीनं पीतवासोऽग्निवर्णकं श्रीवत्सं ब्रह्मसूत्रं च कौस्तुभं च विनैवतं जयापतिं शृङ्गकेतुं सुपुष्परथवाहनं पूर्वाषाढोद्भवं देवं दक्षिणामुखमर्चकेत्। ओं आग्नेयो यस्माद्यजामहे त्वविश्वेशतात्वं हितो न शम्भो वैराजन्ते सुहुतन्निदत्तां प्रैषामदेशोपदानामनादिहीयामेशस्तां दनितां ददातो। पद्माकारमण्डले ओं भूर्भुवस्सवः विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानपायनमावाहयामि तद्दक्षिणे सूत्रवते मावाहयामि वामे जयामावाहयामि सूत्रवते जया सहित श्री विश्वक्सेनाय नमः। प्रणामं समर्पयामि प्रार्थनं समर्पयामि विश्वक्सेनाय नमः पाद्यमर्गमाचमनीयं समर्पयामि। एते स्नानप्लौतवस्त्रोत्तरीयाभरणोपवीतपुष्पगन्धोद्दीपाभ्यासं सर्वोपचाराः विश्वक्सेनाय नमः यथासकं यथास्थानं प्रतिष्ठापयामि। शोभनार्थं क्षेमाय पुनरागमनाय च पुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितमस्तु अस्तु। प्रजापत प्रगतां प्रगतां प्रजापतेः शां यन्तु घोराणि शां यन्तु पापानि शां यन्त्वाधितयः शुभानि वर्धन्तां वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्त्वाधितयः शुभानि वर्धन्तां वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्त्वाधितयः शुभानि वर्धन्तां वर्धन्तां शुभानि। अतो देवा अवन्तु नो गतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा ददे पदं समूढमस्य पागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारगन्ने विष्णो कर्माणि पश्यत गतो व्रतानि पस्पसे इन्द्रस्य युज्यस्य का तद्विष्णो परमं पदकं सदा पश्यन्ति सूरगः दिवीव चक्षुरा दतं तद्विप्रासो विपन्यवो जाग्रमागं सत्समिन्धते विष्णोर्यत्परमं पदम्। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं तस्येमाक्षभिर्गजत्राः स्थिरैरङ्गे स्तुष्टवागं शस्तनोभिर्विषेम देवहितं गतायोः शतमिन्नु शरदोन्ति देवा यत्राणश्चक्राजरसन्तनूनाम् पुत्रासो यत्र पितरो भवन्ति मानो मद्यारेरजदाैर्गन्तो ओहो अदितिर्द्यौरदितिरन्तरिक्षमतिर्माता स पिता स पुत्रः विश्वे देवादितिः पञ्चजनादितिर्जातमदितिर्जनित्वं यत्पुण्यं नक्षत्रं तद्वत्कुर्वेतोपविषं यदा वै सूर्यउदेते अध नक्षत्रं नयते यावत् तत्र सूर्यो गच्छेत् यत्र च गण्यं पश्येत् तावत् कुर्वे तत्कार्ये स्यात् पुण्याः एव कुरुते ओं भूः। श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सव कर्मणि दिने क्रियमाण समस्त कर्मसु स्तण्डिलपरिस्तरणादि सर्वोपकरण द्रव्यशुद्ध्यर्थं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवते जनकर्मणि पुण्याहं भवन्तो ओ ब्रुवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो ओ ब्रुवन्तो पुण्याहं कर्मणोऽस्तु पुण्याहं भवन्तो ओ ब्रुवन्तो पुण्याहं कर्मणोऽस्तु। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु। ओं भूः। वैवाहिक महोत्सव कर्मणि दिने क्रियमाण समस्त कर्मसु सर्वोपकरण द्रव्यशुद्ध्यर्थं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवद्दिजनकर्मणि स्वस्तिं भवन्तो ओ ब्रुवन्तो कर्मणि स्वस्ति स्वस्तिं भवन्तो ओ ब्रुवन्तो कर्मणि स्वस्ति स्वस्तिं भवन्तो ओ ब्रुवन्तो कर्मणि स्वस्ति। वृद्ध्यास्मः व्यैरमसोपसद्या पित्रं देवं मित्रधेयन्नो अस्तु अनुराधान् हविषा वर्धयन्तः शतं जीवेम शरदः वीराः। ओं भूः। श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सव कर्मणि अस्मिन् दिने क्रियमाण समस्त कर्मसु कर्माभ्युदयार्थं सर्वत्र प्रोक्षणार्थं क्रियमाण पुण्याः भगवद्दिजनकर्मणि अर्धिं भवन्तो ओ ब्रुवन्तो कर्मरुध्यताम् अर्धिं भवन्तो ओ ब्रुवन्तो कर्मरुध्यताम् अर्धिं भवन्तो ओ ब्रुवन्तो कर्मरुध्यताम्। वृद्धिः समृद्धिः पुण्याः समृद्धिः आपोहिष्टामयो भुवस्तानवोर्जे ददातना महीरणाय चक्षसे योवस्तिपतमोरसस्तस्य भाजयते हनः उशतेरिव मातरः तस्मा अनङ्गमाम भोगस्य क्षया युजन्वदा आपो जनगताचनः। पवित्रेण पुनः शुक्रेण देवदेद्यत् अग्नि क्रत्वा क्रतो गुम्रणो यत्ते पवित्रमर्चिषे अग्नि विततमन्तरा ब्रह्मतेन पुनीमहि उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागात् यस्ये भक्तेस्तनुवो वितपृष्टाः तया मदन्तः सधमाद्येषु वयग्रश्यामुपतयोरगीणां वैश्वानरो रश्मिभिर्मापनातो वातः प्राणेन शिरोमयो भोः द्यावा पृथिवी पयसा पयोभिः अर्तावरयज्ञिये मा पुनीतां बृहद्भिः सवितस्त्रुभिः वरिशिष्टैर्देवमन्वभिः अग्नै दक्षैः पुनहिमा येन देवा अपुनता येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येते ऋषभिः संवृतकं रसं सर्वकं सपोतमश्नाते स्वदितं मातरिश्वना पावमानीर्गो अध्येते ऋषभिः संवृतकं रसं तस्मै सरस्वते दुहे क्षीरगं सर्पिर्मदोदकं पावमानीश्वस्तयनीः सुदुगाहि पयस्वते ऋषभिः संवृतो रसः ब्राह्मणे समृतकं हितं पावमानीर्दिशन्तु नः इमं लोकमधो अमं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमानीश्वस्तयनैः सुदुगाहि कृतश्चतः ऋषभिः संवृतो रसः ब्राह्मणे समृतकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहेन्द्रस्य नीते सहमापुनातो सोमस्वस्यावरणः समीक्षा यमो राजा प्रमणाभि पुनातमा जातवेदा मोर्जयन्त्या पुनातो तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे। ॐ शान्ति शान्ति शान्तिः। देवर्पिजो दक्षिणागां दिशमासां पितरो मार्जगन्तां प्रते एचां दिशक्रप्रसभो मार्जगन्ताम् उदये एचां दिश्यापवशतगो वनस्पतगो मार्जगन्ताम् ऊर्ध्वागां दिशग्नत्संपुंसरो यज्ञपितर्मार्जगन्ताम् अधोदरादरे नागे एभ्यो मार्जगन्ताम् अनोरणीयान् महतो महीयान् आत्मा गुहायान् निहितोऽस्य जन्तोः तमकृतं पश्यति वेतशोको धातुप्रसादान् महिमानमीशम् सप्त प्राणा प्रभवन्ति तस्मात् सप्ताक्षिषः समिदः सप्त जिह्वाः सप्त इमे लोकायेषु चरन्ति प्राणा गुहाशयान् निहिता सप्त सप्ताः अतः समुद्रा गिरयश्च सर्वेऽस्मात् सिन्धन्ते सिन्धवः सर्वरूपाः अतश्च विश्वावौषधगोरसाशगैनेश भूतस्तश्चत्यन्तरात्मा ब्रह्मा देवानां पदवी कवीनां ऋषिर्विप्राणां महिषो मृगाणां श्येनो गृध्रानागस्वतिर्वरागः सोमः पवित्रमत्येतिरेभन्ने वरुणाय नमः विश्वक्सेनाय नमः पुनः पाद्यर्घाचमनीयं समर्पयामि। वरुणाय नमः विश्वक्सेनाय नमः यथासुखं यथास्थानं प्रतिष्ठापयामि। शोभनार्थं क्षेमाय पुनरागमनाय च। प्रतिसरवन्दन देवताराधनं करिष्ये। ओम शिशिवो हव्येति प्रोक्ष। ओम शन्नो मितत्तां तपसो जहर्तां स्वयंभुरग्निगे अमृतगे अमृताय। ओम भूर्भुवस्सवः। ओम शेषमावाहगामि सहस्रशीर्षमावाहगामि अनन्तमावाहगामि नागराजमावाहगामि शेषाय नमः। पुष्पेनासनं परिकल्पयामि प्रणामं समर्पयामि प्रार्थनं समर्पयामि। शेषाय नमः। पाद्यमर्गमाचमनीयं समर्पयामि। शेषाय नमः। एते स्नानप्लोतवस्त्रोत्तरीयाभरणोपवीतपुष्पगन्धधूपदीपार्घ्य नैवेद्य ताम्बूलादि सर्वोपचाराः सर्वात्मकः सुप्रीतः सुप्रसन्ना वरदा भवन्तु। हरिः ओं स्वस्ति नो मिमीतामश्विना भगस्वस्ति देव्यतिरनर्वणः स्वस्ति पूषामसुरो ददातु स्वस्ति द्यावा पृथिवी सुचेतुना स्वस्तगे वायुमुपब्रवामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तगे स्वस्तग आदित्यासो भवन्तु नः। विश्वे देवानो अद्या स्वस्तगे वैश्वानरो वसरग्नि स्वस्तगे देवा अवन्तृभुव स्वस्तगे स्वस्ति नो रुद्रपात्मसः स्वस्ति मित्रावरुणा स्वस्ति पद्ये रेवते स्वस्ति नेन्द्रश्च अग्निश्च स्वस्ति नो दिते कृते स्वस्ति पन्थामनुचरेम सूर्या चन्द्रमसा विवा पुनर्ददताग्नदा जानता सङ्गमेमहि स्वस्तगणं तार्क्ष्यमरिष्टनेमि महद्भूतं वागसं देवतानाम् असुरग्नमिन्द्राशकं समत्स बृहद्यशो नवमीवारुहेमा अम्भोम च माङ्गीरसं गयं च स्वस्यात्रेयमनसा शतार्क्षं प्रगतपानिशरणं प्रपद्ये स्वशिषं पादे स्वभयन्नो अस्तु। ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं शुभगं शुभम्। Bye. श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि औपासनाग्नौ आघारकर्म करिष्ये। एतोन्विन्द्रं स्तवाम शुद्धं शुद्धेन साम्ना शुद्धैरुग्धैर्वा वृद्धांसं शुद्ध आसेर्वान्ममत्तो इन्द्रशुद्धो न आगहि शुद्ध शुद्ध हि ऋतुभिः शुद्धो रगं निदारग शुद्धो ममद्दि सौम्यः इन्द्रशुद्धो हिनो रगं शुद्धो रत्नानि दाशसे शुद्धो वृत्राणि जग्नसे शुद्धो वाचं शिशाससे स्तण्डिले भूमिमावाहयामि मयि देवा द्रविणमागसन्तां। सोमराजन् उद्धन्यमानमस्य अमेद्यमपपाप्मानं शिवानः सन्तु प्रतिशतसरसन्नो माता प्रतिवेशोपसाताः कोपक्षत्रेण सौम्याः तृणद्भगं रशना होत विगंशत्। ॐ जातवेदो भुवनस्य रेतः सञ्चतपसो विगच्छते हव्यवाहकं शमी गर्भार्जन्योमयो भूः घृतप्रतीको घृतप्रशस्वा सरितो वहन्ते घृतं पिबन्सु यचा यक्षि देवान् आयुर्धाग्नि हविषोजशानो घृतप्रतीको घृतयो निरेधे घृतं पीत्वा मधुचारुगव्यं पितैव पुत्रमभिरक्षतादिमम्। ॐ अग्न आयाहि विदगे गृणानो हव्यदातगे निहोता दत्सि बर्हिषे अदितेन मन्यस्वा अनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितप्रसवा। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषेमतः सुरुचो वेन आवह सपुत्निका उपमास्य शतस्य को नम सतस्य विवह। ॐ भूर्भुवस्सवः ब्रह्माणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि मासकं सोमो वीरं कर्मण्यं ददातो साधन्यं विदद्यकं सवेगं विदुश्रवणं यददासदस्मै। ॐ भूर्भुवस्सवः सोममावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्य समर्चनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवता वर्धयत्वं नागस्य सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञमिदमार्षदेः। ॐ प्रोक्ष सोमन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवता वर्धयत्वं नागस्य पृष्ठे यजमानो अस्तु सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञमिदमानं च देः। ॐ प्रोक्ष पात्रादावामादाय प्रसवां पवित्रेण वसो सौर्यसरस्विभिः कृष्णो अस्या करेष्टो अग्नये त्वा स्वाहा वेदरसवर्षे त्वा स्वाहा स्वाहा दिवे त्वा अन्तरिक्षा गत्वा पृथिव्ये त्वा पोषा गत्वा विष्णोस्तोपोषिति प्राच्याम् दक्षिणतो विष्णोस्तोपोषि उत्तरतपदे ॐ विष्णुमावाहयामि ॐ महाविष्णुमावाहयामि ॐ सदा विष्णुमावाहयामि ॐ यापिनारायणमावाहयामि श्रुतासे घृतासे ध्रुवासे तरुणासे वानस्पत्योसे देवेभ्यः सुन्दस्वा अनया पृथिव्यापो गृहीष्यामि। ॐ ब्रह्मणपप्रणेष्यामि सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञमिजमानं च देः। ॐ प्रणग ॐ सौमापप्रणेष्यामि पृष्ठे यजमानो अस्तु सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञमिजमानं च देः। ॐ प्रणग को प्रणयतो घृतं विहरामि चरं विहरामि दक्षिणप्रणितौ ब्राह्मणतीर्थेन। ॐ प्रजापतिमावाहयामि अग्निमावाहयामि सोममावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोमामावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसुनावाहयामि मरुतावाहयामि रुद्राणावाहयामि अपवस्पृश्य। ॐ श्रीविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनामावाहयामि पूषाणमावाहयामि कक्षमावाहयामि कक्षदेवतसोमावाहयामि औपासनग्नमावाहयामि यज्ञदेवदुष्वान् देवानावाहयामि सर्वदेवानावाहयामि। आज्यभागे ॐ प्रजापतये जुष्टं निर्वपामि, इन्द्राय जुष्टं निर्वपामि, अग्नये जुष्टं निर्वपामि, सोमाय जुष्टं निर्वपामि, अग्नये जुष्टं निर्वपामि, सोमाय जुष्टं निर्वपामि, अग्निसोमाभ्यागं जुष्टं निर्वपामि, प्रजापतये जुष्टं निर्वपामि, ब्रह्मणे जुष्टं निर्वपामि, इन्द्राय जुष्टं निर्वपामि, वसुभ्यो जुष्टं निर्वपामि, मरुद्भ्यो जुष्टं निर्वपामि, रुद्रेभ्यो जुष्टं निर्वपामि। अपोपस्पृश्य ॐ श्री विष्णवे जुष्टं निर्वपामि, बृहस्पतये जुष्टं निर्वपामि, मित्राय जुष्टं निर्वपामि, वरुणाय जुष्टं निर्वपामि, आदित्येभ्यो जुष्टं निर्वपामि, अश्विभ्यां जुष्टं निर्वपामि, पूष्णे जुष्टं निर्वपामि, कक्षाय जुष्टं निर्वपामि, कक्षदेवत सोमाय जुष्टं निर्वपामि, औपासनज्ञाय जुष्टं निर्वपामि, यज्ञदेवेभ्यो देवेभ्यो जुष्टं निर्वपामि, सर्वदेवेभ्यो जुष्टं निर्वपामि। आज्यं तृप्यतिश्रगामि, चरुं तृप्यतिश्रगामि। अग्निर्ज्योतिरसि, अग्निर्ज्योतिरसि समितिसि स्वाहा। चित्पतिस्त्वा परात्पच्छिद्रेण पवित्रेण वसो सूर्यस्य स्वाहा। वाक्पतिस्त्वा पुनात्पच्छिद्रेण पवित्रेण वसो सूर्यस्य स्वाहा। देवस्त्वा सवितार्पणात्पच्छिद्रेण पवित्रेण वसो सूर्यस्य स्वाहा। करसम्पूर्णा वा समितो गृहीत्वा मूलाग्राभ्यां कृतकस्पर्शयित्वा ॐ इन्द्राय नमः, ॐ अग्नये नमः, ॐ यमाय नमः, ॐ निरुक्तये नमः, ॐ वरुणाय नमः, ॐ वायुवे नमः, ॐ कुबेराय नमः, ईशानाय नमः, ॐ अग्नये नमः, ॐ जातवेदसे नमः, ॐ सहौजसे नमः, ॐ अजिराप्रभवे नमः, ॐ नर्याधसे नमः, ॐ पङ्क्तिराधसे नमः, ॐ विसर्पिणे नमः, ॐ अग्निपुरुषाय नमः। सरस्वते नमः देवसवित प्रसभा। ॐ अयन्त युद्म आत्मा जातवेदस्ते नेद्यस्व वर्धस सिद्धवर्धगचास्मान् प्रजगा पशुभिः ब्रह्मवर्चसैन्नान्नाद्येन समयदा अस्मिन् आकारकर्मणि ब्रह्मन् सोममिद्ममाधास्ते आदस्वा समेदग स्वाहा। वायव्यादाग्नेयान्तं प्रजापतये स्वाहा। नैऋत्यादेशानान्तम् इन्द्राय स्वाहा। अग्नये स्वाहा। सोमाय स्वाहा। अग्नये स्वाहा। सोमाय स्वाहा। अग्निसोमाभ्याग स्वाहा। प्रजापतये स्वाहा। ब्रह्मणे स्वाहा। इन्द्राय स्वाहा। वसुभ्य स्वाहा। मरुद्भ्य स्वाहा। रुद्रेभ्य स्वाहा। अपौपस्पृश्य ॐ श्री विष्णवे स्वाहा। बृहस्पतये स्वाहा। मित्राय स्वाहा। वरुणाय स्वाहा। आदित्येभ्य स्वाहा। अश्विभ्यां स्वाहा। पोष्णे स्वाहा। कक्षाय स्वाहा। कक्षदेवत सोमाय स्वाहा। औपासनज्ञाय स्वाहा। यज्ञदेवतश्वेभ्यो देवेभ्य स्वाहा। सर्वदेवेभ्य स्वाहा। द्रव्याभिगार्घ्य चरकं सावित्राद्भिर्गृहीत्वा पुनरभिगार्घ्य ॐ भू स्वाहा। ॐ भुव स्वाहा। ॐ शिव स्वाहा। ॐ भूर्भुव स्व स्वाहा। अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविता प्रासावेः। अस्य देवदेवस्य भगवतो नरगणेश श्री श्रीनिवासस्वामिनः वैवाहिकमहोत्सवकर्मणि औपासनाग्नौ कृता आघारान्ते स्वरमन्त्रतन्त्र श्रुतिविपर्यास न्यूनातिरिक्त सर्वदोष प्रायश्चित्तार्थम् अतो देवादिषड्वैष्णवाहुतिर्होष्ये। अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवित प्रसवा। ॐ मतो देव अवन्तनो गतो विष्णुर्विचक्रमे पृथिव्यां सप्तताम विस्वाहा। इदं विष्णुर्विचक्रमे त्रेधा नदते पदं समूढमस्य पाकं सरे स्वाहा। त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा। विष्णो कर्माणि पश्यत गतो व्रतानि पस्पसे इन्द्रस्य युज्यस्य का स्वाहा। तद्विष्णो परमं पदकं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततग् स्वाहा। तद्विप्रासौ विपञ्जवो जाग्रवाकं सत्समिन्दते विष्णोर्यत्परमं पदग् स्वाहा। ॐ भू स्वाहा। ॐ भुव स्वाहा। ॐ शिव स्वाहा। ॐ भूर्भुव स्व स्वाहा। अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविता प्रासावेः। ఆడరు పాడరు అప్సరోగణము ఆడరు పాడరు అప్సరోగణము వీడే మూలింద్రుని. తిరుమల రమణుని కళ్యాణమునకు తమినదే గరుడ ధ్వజమెసగే. కమలారమణుని కళ్యాణమునకు తమినదే గరుడ ధ్వజమెసగే. కైమలుచు మ్రోసెను దివ్య దుందుగులు గమనించరు దివి గల దేవతలు. కైమలుచు మ్రోసెను దివ్య దుందుగులు గమనించరు దివి గల దేవతలు. ఆడరు పాడరు అప్సరో గణము వీడేమోలిందరో విభవము నేడు. ఆడరు పాడరు అప్సరో గణము. ఆడరు పాడరు అప్సరో గణము. వెలయగ లక్ష్మీ విభుని పెండ్లికిని బలసి అంకురార్పణమదివో. వెలయగ లక్ష్మీ విభుని పెండ్లికిని బలసి అంకురార్పణమదివో. కలగొనని చేరు గంధాక్షతలవే చెలగి కైకొనరు శ్రీ వైష్ణవులు. కలగొనని చేరు గంధాక్షతలవే చెలగి కైకొనరు శ్రీ వైష్ణవులు. ఆడరు పాడరు అప్సరో గణము వీడేమోలిందరో విభవము నేడు. ఆడరు పాడరు అప్సరో గణము. ఆడరు పాడరు. కేయూరాంగదహార కుండలధరం దీప్తం విశ్వధరం విభం సుచక్రశంకం కటివరదహస్తం స్వర్ణాంబరం రత్నకిరీటమకర కుండలధరం సువక్ష విలసత్ శ్రీవత్స చిహ్నం భజే. ప్రళంబ సూత్రోజ్వలమాల్యభూషణం నమామ్యహం శ్రీవేంకటశైలనాయకం. నారాయణం సకమలం సకలామరేంద్రం వైఖానసం మమ గురుం నిగమాగమేంద్రం భృగ్వత్రికశ్యపమరీచి ముఖాన్ మునీంద్రాన్ సర్వానహం కులగురం ప్రణమామి మూర్ధా. అత భగవతో మహాపురుషస్య శ్రీమదాది నారాయణస్య అచింత్యా పరిమిత శక్త్యా భ్రియమాణస్య మహాజలౌకస్య మధ్యే పరిభ్రమమాణానాం అనేకకోటి బ్రహ్మాండానామేకతమే పృథివ్యప్తేజో వాయవ్యాకాశ మహదవ్యక్తాఖ్య సప్తావరణైరావృతే అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీ వరాహ కూర్మానంత అష్టదిగ్గజోపరి ప్రతిష్ఠితానాం అతల బితల సుతల తలాతల రసాతల మహాతల పాతాలాఖ్య సప్తలోకానాం ఊర్ధ్వభాగే భూలోకే భువర్లోక సువర్లోక మహర్లోక జనోలోక తపోలోక సత్యలోకాఖ్య షల్లోకానాం అధోభాగే మహానాళాయమానస్య ఫణిరాజస్య శేషస్య సహస్రఫనామణిమండలమండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రతేకాఖ్య అష్టదిగ్ధంతి శుండాదండోత్తంబితే అమరావతే తేజోవతే సంయమనే రక్షోవతే సింధుమతే గంధవత్యలకావతే యశోవతే త్యష్టదేవపరే విరాజితే ఇంద్రాగ్నియమ నిరృతి వర్ణవాయు కుబేరేశానాఖ్య అష్టలోకపాలక పరిపాలితే లోకా లోకాచలబలిగితే జంబూ ప్లక్షకుశ క్రౌంచ శాకశాల్మలి పుష్కరాఖ్య సప్తద్వీపదీపితే మహేంద్రమలయ సఖ్య సుక్తి అదృక్షవద్వింధ్య పారియాత్రాఖ్య సప్తకులపర్వత విరాజితే భారత కింపురుష హారీళావృత పద్మాశ్వకేతుమాలా హిరణ్యక్రమణక కురువర్షాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే ఇంద్రకశేరు తామ్రకబస్తి పున్నాక గంధర్వ సౌమ్య వ్రణవ్రతాఖ్య నవఖండానాం మధ్యే భరతఖండే మహాసరోరుహాకార 50 కోటి యోజన విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబోద్వీపే దండకారణ్యే ప్రజాపతి క్షేత్రే కర్మభూమౌ అవంతి కురుక్షేత్రాది సమభూమధ్యరేఖాయ పూర్వదిగ్భాగే శ్రీ ఆదివరాహ క్షేత్రే శ్రీ వెంకటాచలే. कृष्णा कावेर्योः मध्यप्रदेशे सत्यव्रतक्षेत्रे सकलदेवता सन्निधौ सकलजगत्स्रष्टुः परार्धद्वयजीविनो ब्रह्मणो द्वितीयपरार्धे प्रथमवर्षे प्रथमपक्षे प्रथमेहनि द्वितीयगामे त्रयोदशघटिका 42 द्विघटिकासु गतासु तृतीयमुहूर्ते प्रथमप्राणायामकाले पुरुहूतनामधेयेन्द्रसमये पार्थिवकूर्म प्रळगानन्त श्वेतवराह ब्रह्म सावित्राख्य सप्तकल्पानां मध्ये पञ्चमे श्वेतवराहकल्पे स्वायंभुवस्वारेषु शोत्तमतामसरैवत चाक्षुषवैवस्वत सूर्यसावर्णी धर्मसावर्णी दक्षसावर्णी रुद्रसावर्णी ब्रह्मसावर्णी इन्द्रसावर्णी वेदसावर्णाख्य चतुर्दशमन्वन्तराणां मध्ये सप्तमे वैवस्वतमन्वन्तरे तत्रैकसप्ततिमहायुगानां सप्तविंशतिमहायुगेष्वतीतेषु तदुपर्यष्टाविंशतितमे महायुगे 28सहस्रान्वितसप्तदशलक्षाब्दे कृतयुगे ज्ञाते 96सहस्रान्वितद्वादशलक्षाब्दे त्रेतायुगे ज्ञाते 64सहस्रान्वित अष्टलक्षाब्दे द्वापरयुगे ज्ञाते 32सहस्रान्वितचतुर्लक्षाब्दे वर्तमाने कलियुगे प्रथमपादे युधिष्ठिरविक्रमार्कशालिवाहनविजयाभिनन्दन नागार्जुनकल्किभूपाख्य षट्चकानां मध्ये तृतीये शालिवाहनशके अस्मिन् देशे वर्तमानव्यवहारिकचान्द्रमानेन प्रभवादिषष्टिसंवत्सराणां मध्ये शुभमुहूर्ते मम अनेकजन्मसु इह जन्मनि च एतत्क्षणपर्यन्तं बाल्ययौवनकौमारवार्धकेषु रहसि प्रकाशे च आवृत अनावृत महापातकादि समस्तदुरितक्षयार्थं दशपूर्वेषां दशापरेषां मद्वंशानां मातृवंशानां सर्वेषां पितॄणां च कुम्भीपाकलोहितधामा तपसङ्गाता कालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तिलैः सूर्यमण्डलपर्यन्तं कृतराशेर्वर्षसहस्रावसाने एकैकतिलापकर्षणक्रमेण सर्वनाश्यपकर्षणसंहितकाले श्रीहरिलोके निवाससिद्ध्यर्थं त्रिगुणीकृत अग्निष्टोम अतिरात्राप्तोर्याम सान्तपनवाजपेय पौण्डरीक अश्वमेधादि शतक्रतुपुण्यबलावाप्त्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्य पदमिति चतुर्विध मोक्षफलसिद्ध्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीभूमिलीला समेतस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य एतत् शेषाचलनिवासिनः श्री श्रीनिवासस्वामिनः परव्योह विभव अंतर्गामी अर्चा स्वरूप रूप गुण विभवैश्वर्यादि निरूपक श्री विखनो मुनीन्द्र मतानुसारिभिर्भगवादिभिर्मन्वादिभिर्वशिष्ठादिभिर्दिव्य महर्षिरुक्त गृह्य धर्मशास्त्र पुराण इतिहास प्रतिपादित कन्यादान कल्पोक्त सकल फलावाप्त्यर्थं कन्यादानं करिष्ये। अस्य श्रीमदादि नारायणस्य अनेककोटि ब्रह्माण्डनायकस्य अनंत कल्याण गुणगण गांभीर्यस्य दिव्यमंगल विग्रहस्य सुदर्शन पांचजन्य नंदक कौमोदकी सारंग दिव्य पंचायुधालंकृत कोटि सूर्य समप्रकाशस्य श्रीमतो वैकुंठनायकस्य श्रीमद्वैखानस भगवच्छास्त्रोक्त मार्गेण आंगिरस पारस्पत्य भारद्वाज त्रयार्षेय प्रभरान्वित भारद्वाज गोत्रोद्भवस्य पंचविध व्यूह भेदेन प्रवर्तमानस्य परव्यूह विभव अंतर्यामी अर्चावतार रूपकस्य श्री महाविष्णोः परब्रह्मणो नप्त्रे आंगिरस पारस्पत्य भारद्वाज त्रयार्षेय प्रभरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयस्वकर्मणोऽप्यादिवशात् उत्पत्तिस्थितिलयकारणस्य श्रीमहाविष्णोः परवासुदेव शर्मणः पौत्रायाम् आंगिरस पारस्पत्य भारद्वाज त्रयार्षेय प्रभरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुटमकुटमणिकिरण विजृंभित पादारविन्दस्य अर्चावतार भगवत प्रद्युम्नावतारकस्य श्रीमहाविष्णोः आदिनारायण शर्मणः पुत्रायाम् आंगिरस पारस्पत्य भारद्वाज त्रयार्षेय प्रभरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटकटक केयूरहार दिव्याभरण भूषिताय। శ్రీవత్సాంకితవక్షస్కాయ కౌస్తుభాలంకృతాయ దివ్యమాల్యోపేతశోభితాయ దివ్యపీతాంబరధరాయ ప్రపన్న పారిజాతాయ స్వర్ణగరుడవాహనారూఢాయ నిజావతారాయ అచింత్యాద్భుత నిత్య యౌవన స్వభావ లావణ్య తేజో దివ్య రూపకాయ అఖిల శాఖాధ్యాయినో అఖిల లోక పవిత్ర రూపాయ శ్రవణ నక్షత్రే మకర రాశౌ జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ. ఋగ్యజసామదర్వణజ్ఞసూత్రోద్భవస్య చతుర్వేదశాఖాధ్యాయనీం భార్గవచవనాప్నువాన్ ఔర్వవేదల పంచార్షేయ ప్రవరాన్విత భార్గవసగోత్రోద్భవేం సర్వాలంకారవతేం సకల సురాంగణా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీం ఆనందగుణాత్మికాం మూల ప్రకృతి రూపాం భృగో సంకల్పతనగాం ఉత్తర ఫల్గుని నక్షత్రే కన్యా రాశౌ జాతాం అయోనిజాం శ్రీదేవే నామ్నీం ఇమాం కన్యాం వృణీమహే దాస్యామి. ఋగ్యజసామదర్వణజ్ఞసూత్రోద్భవస్య చతుర్వేదశాఖాధ్యాయనీం కాశ్యపావత్సారణైద్రువతర్గార్షేయ ప్రవణాన్విత కాశ్యపసగోత్రోద్భవేం సర్వాలంకారవతేం సకలసురాంగణా సంసేవిత పాదారవిందాం శ్రీ మహావిష్ణోః అత్యంత మనోహరీం అత్యంత సౌందర్యవతేం బహుశ్యామలాంగీం కశ్యప సంకల్పతనగాం రేవతీ నక్షత్రే మీనరాశౌ జాతాం అయోనిజాం భూదేవే నామ్నీం ఇమాం కన్యాం వృణీమహే దాస్యామి. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోకదికేశగా. కన్యాం స్వలంకృతాం సాధ్యేం శశేనాయ సమేధసే ప్రగతోహం ప్రగచ్ఛామి ధర్మకామార్థసిద్ధగే. విశ్వంభరా సర్వభూతా సాక్షిణ్యా సర్వా దేవతాః ఇమాం కన్యాం ప్రదాస్యామి ప్రీణాత కమలాపతేః. కన్యాదానముహూర్తస్సు ముహూర్తోऽస్తు భవంతో మహాంతో గృహ్ణంతు సుముహూర్తోऽస్తు సుప్రతిష్ఠితమస్తు. శ్రీవాస శ్రీ వెంకటేశ గోవింద గోవింద. కళ్యాణాద్భుతగాత్రాయ కామితార్థప్రదాయినే శ్రీమద్వేంకటనాథాయ శ్రీనివాసాయ తే నమః. ఆనందతీర్థవరదే దానవారణ్యపావకే జ్ఞానదాయిని సర్వేశే ಶ್ರೀನಿವಾಸೇಸ್ತು ಮೇ ಮನಃ. ನಾವೆಲ್ಲರೂ ಕೂಡ ಮಹಾಭಾಗ್ಯವಂತರು, ಭಾಗ್ಯದ ನಿಧಿಯಾಗಿರ್ತಕ್ಕಂತಹ ಶ್ರೀ ಶ್ರೀನಿವಾಸನ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವ ವಿಶೇಷವಾಗಿರ್ತಕ್ಕಂತಹ ಅವಕಾಶವನ್ನು ಪಡೆದುಕೊಂಡಿದ್ದೇವೆ. ಸ್ವಾಮಿ ಬಹಿರ್ಮುಖನಾಗಿ ನಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ತನ್ನ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಉತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವಂತಹ ಭಾಗ್ಯವನ್ನು ಕಲ್ಪಿಸಿಕೊಟ್ಟಿದ್ದಾನೆ. ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಅಮ್ಮನವರು ಸ್ವಾಮಿಯ ಮಾರ್ಗವನ್ನೇ ಅನುಸರಿಸುತ್ತಾ ಭಕ್ತ ಕೋಟಿಯನ್ನು ಅನುಗ್ರಹಿಸುತ್ತಿದ್ದಾರೆ. ಒಂದು ಸಿಂಹಾಸನದಲ್ಲಿ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ದೇವರು ಅತ್ಯಂತ ಅದ್ಭುತವಾದ ರೀತಿಯಿಂದ ಬಂಗಾರದ ಹಾರಗಳಿಂದ, ಹೂಮಾಲೆಗಳಿಂದ, ಕಿರೀಟ ಕಂಕಣಗಳಿಂದ ವಿರಾಜಿಸುತ್ತಿದ್ದರೆ, ಕೇಯೂರಗಳಿಂದ ದಿವ್ಯವಾದಂತಹ ಪಟ್ಟು ವಸ್ತ್ರ, ರೇಷ್ಮೆಯ ವಸ್ತ್ರಗಳಿಂದ ಅಲಂಕೃತನಾಗಿ ಭಕ್ತ ಕೋಟಿಯನ್ನು ತನ್ನ ದರ್ಶನದ ಮುಖಾಂತರ ಅನುಗ್ರಹಿಸುತ್ತಿದ್ದರೆ, ಮತ್ತೊಂದು ಕಡೆ ಅದೇ ಮಾರ್ಗವನ್ನೇ ಅನುಸರಿಸುತ್ತಾ ಶ್ರೀದೇವಿ ಭೂದೇವಿಯಮ್ಮನವರು ಕೂಡ ನಮ್ಮೆಲ್ಲರನ್ನು ಅನುಗ್ರಹಿಸುತ್ತಿದ್ದಾರೆ. ಸ್ವಾಮಿಯ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಅರ್ಚಕ ವರೇಣ್ಯರು ವೈಖಾನಸ ಆಗಮ ಹೇಳಿದಂತಹ ವಿಧಿವಿಧಾನಗಳನ್ನು ಅನುಸರಿಸುತ್ತಾ ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ, ಶ್ರದ್ಧೆಯಿಂದ ಕಲ್ಯಾಣೋತ್ಸವದ ಅಂಗವಾಗಿರುವಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನಾದಿ ಕಾರ್ಯಕ್ರಮಗಳನ್ನು ನೆರವೇರಿಸಿಕೊಟ್ಟು ಈಗ ಮಂಗಳಕರವಾದಂತಹ ಮಾಂಗಲ್ಯ ಪೂಜೆ ಅನ್ನುವ ಘಟ್ಟವನ್ನು ನೆರವೇರಿಸಿಕೊಡುತ್ತಿದ್ದಾರೆ. ಶುದ್ಧೋದಕದಿಂದ ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯಗಳನ್ನು ಅಭಿಷೇಕಿಸಿ ಸ್ವಾಮಿಯ ಮುಂಭಾಗದಲ್ಲಿ ಬೆಳ್ಳಿಯ ಹರಿವಾಣ, ಅದರ ಮೇಲೆ ತೆಂಗಿನಕಾಯಿ, ಅದರ ಮೇಲೆ ಆ ಮಾಂಗಲ್ಯಗಳು ಇರುವಂತೆ ಮಾಡಿ ಮಾಂಗಲ್ಯದ ಅಲಂಕಾರವನ್ನು ಮಾಡಿ ಅರಶಿಣ, ಕುಂಕುಮ, ಗಂಧ, ಪುಷ್ಪ, ಅಕ್ಷತೆಗಳನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಅನೇಕ ಉಪಚಾರ ಪೂಜೆಗಳನ್ನು ಕೂಡ ಸಲ್ಲಿಸುತ್ತಾ ಸರ್ವಮಂಗಳ ಮಾಂಗಲ್ಯೆ ಶಿವೆ ಸರ್ವಾರ್ಥ ಸಾಧಿಕೆ ಶರಣ್ಯೆ ತ್ರ್ಯಂಬಕೆ ದೇವಿ ನಾರಾಯಣಿ ನಮೋಸ್ತುತೆ ಎಂಬುದಾಗಿ ಆ ಮಾಂಗಲ್ಯದ ಅಭಿಮಾನಿನಿಯಾಗಿರ್ತಕ್ಕಂತಹ ಶ್ರೀ ಮಹಾಲಕ್ಷ್ಮಿಯನ್ನು ಸ್ತುತಿಸುತ್ತಾ ನಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ವಿಶೇಷವಾದ ಸಾಧನೆಯನ್ನು ಮಾಡುವ ಅವಕಾಶವನ್ನು ಕಲ್ಪಿಸಿಕೊಟ್ಟಿರುವಂತಹದ್ದು. ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿಯ ಸೌಹಾರ್ದತೆಯಿಂದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಇಂತಹ ಸರ್ವಶ್ರೇಷ್ಠವಾಗಿರತಕ್ಕಂತಹ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗಿಗಳಾಗುತ್ತಿದ್ದೇವೆ, ಭಗವಂತನ ಪರಮಾನುಗ್ರಹಕ್ಕೆ ಪಾತ್ರರಾಗುತ್ತಿದ್ದೇವೆ. ತನ್ನ ಕೃಪಾಪೂರ್ಣವಾದ ದೃಷ್ಟಿಯನ್ನು ನಮ್ಮ ಮೇಲೆ ಬೀರ್ತಾ ಇದ್ದರೆ ಲೋಕದಲ್ಲಿ ನಮಗೆ ಯಾವುದೂ ಅಸಾಧ್ಯ ಇಲ್ಲವೇ ಇಲ್ಲ, ಎಲ್ಲವೂ ಕೂಡ ಸುಲಭ ಸಾಧ್ಯವೇ. ಅಂತಹ ಅನುಭವವನ್ನು ಪ್ರತಿಯೊಬ್ಬ ಭಕ್ತರಿಗೂ ಕೂಡ ಉಂಟು ಮಾಡುತ್ತಾ ನಿಜ ಭಕ್ತರನ್ನು ವಿಶೇಷವಾಗಿ ಅನುಗ್ರಹಿಸುತ್ತಾ ಶತ್ರುಗಳನ್ನು ಕೂಡ ಯಾರು ಭಗವಂತನನ್ನು ದ್ವೇಷಿಸ್ತಾರೋ ಅಂಥವರನ್ನು ಕೂಡ ಅನುಗ್ರಹಿಸ್ತಕ್ಕಂತಹ ಕರುಣಾ ಸಮುದ್ರ ಸ್ವಾಮಿ ಶ್ರೀ ಶ್ರೀನಿವಾಸ. ಅಂತಹ ಆ ಶ್ರೀನಿವಾಸನ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಕಲಿಯುಗದಲ್ಲಿ ಶ್ರೀನಿವಾಸ ದೇವರನ್ನು ಭಕ್ತರು ವಿಶೇಷವಾಗಿ ನಂಬ್ತಾರೆ. ಭಗವಂತನನ್ನೇ, ಶ್ರೀ ಶ್ರೀನಿವಾಸನನ್ನೇ ಆಪದ್ರಕ್ಷಕ ಅನಾಥ ಬಂಧು ಎಂಬುದಾಗಿ ಸಂಬೋಧಿಸುತ್ತಾ ಆ ಸ್ವಾಮಿಯ ಚರಣಕಮಲಗಳನ್ನು ಯಾವಾಗಲೂ ಕೂಡ ಆಶ್ರಯಿಸೇ ಇರತಕ್ಕಂಥವರು. ಸಂಕಟ ಬಂದಾಗ ವಿಶೇಷವಾಗಿ ಆ ವೆಂಕಟರಮಣನ ಸ್ಮರಣೆಯನ್ನು ಮಾಡ್ತಕ್ಕಂತಹದ್ದು. ಅಹಂ ದೂರತಸ್ಥೇ ಪದಾಂಭೋಜಯುಗ್ಮ ಪ್ರಣಾಮೇಚ್ಛಯಾಗತ್ಯ ಸೇವಾಂ ಕರೋಮಿ ಸಕೃತ್ ಸೇವೆಯ ನಿತ್ಯ ಸೇವಾ ಫಲಂ ತ್ವಂ ಪ್ರಯಚ್ಛ ಪ್ರಯಚ್ಛ ಪ್ರಭೋ ವೆಂಕಟೇಶ ಎಂಬುದಾಗಿ ಆ ವೆಂಕಟೇಶ್ವರ ಸ್ವಾಮಿಯನ್ನು ಪ್ರಾರ್ಥಿಸುವಂತಹದ್ದು. ಬಹಳ ದೂರದಿಂದ ಬಂದಿದ್ದೇನೆ ಸ್ವಾಮಿ, ನಿನ್ನ ಪಾದಪದ್ಮಗಳನ್ನು ಮುಟ್ಟಿ ನಮಿಸಿ ಭಜಿಸಿ ವಿಶೇಷವಾಗಿ ಸಾಧನೆಯನ್ನು ಮಾಡಬೇಕು ಅಂತ ಅಂದುಕೊಳ್ತಾ ಇದ್ದೇನೆ. ಒಮ್ಮೆ ಮಾತ್ರ ನಿನ್ನ ಪಾದಪದ್ಮಗಳನ್ನು ನೋಡುವ ಭಾಗ್ಯ ನಾನು ಪಡೆಯಲಿಕ್ಕೆ ಸಾಧ್ಯ. ಆ ಒಮ್ಮೆ ಮಾಡಿದಂತಹ ಆ ಸೇವೆಯಿಂದಲೇ ಸಂತುಷ್ಟನಾಗಿ ನಿತ್ಯವೂ ಆ ಸೇವೆಯನ್ನು ಮಾಡಿದರೆ ಏನು ಫಲವನ್ನು ಕೊಡಬೇಕು ಅಂತಹ ಫಲವನ್ನು ಕೊಟ್ಟು ನನ್ನನ್ನು ಉದ್ಧರಿಸು ದೇವಾದಿದೇವ ಹೇ ಶ್ರೀನಿವಾಸ ಎಂಬುದಾಗಿ ಆ ಶ್ರೀನಿವಾಸ ದೇವರನ್ನು ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಪ್ರಾರ್ಥಿಸೋಣ. ಭಗವಂತ ವಿಶೇಷವಾದಂತಹ ಅಭಿಮಾನವನ್ನು ತನ್ನ ಭಕ್ತರ ಮೇಲೆ ಇರಿಸಿರುತ್ತಾನೆ. ಭಕ್ತರ ಭಕ್ತಿಗೆ ಅಧೀನನಾಗಿ, ಭಕ್ತಿ ಪಾಶದಿಂದ ಬದ್ಧನಾಗಿ ಭಕ್ತರನ್ನು ಎಲ್ಲ ಸಮಯದಲ್ಲಿಯೂ ಕೂಡ ರಕ್ಷಿಸುವ ಹೊಣೆಗಾರಿಕೆಯನ್ನು ಹೊತ್ತುಕೊಂಡಿರುತ್ತಾನೆ. ರಕ್ಷತೀತ್ಯೇವ ವಿಶ್ವಾಸ, ಆ ಭಗವಂತ ನಮ್ಮ ರಕ್ಷಣೆಯನ್ನು ಮಾಡೇ ಮಾಡ್ತಾನೆ ಎಂಬುದಾಗಿ ಯಾರು ದೃಢವಾಗಿ ವಿಶ್ವಾಸವುಳ್ಳವರಾಗಿರುತ್ತಾರೋ ಅವರ ವಿಶ್ವಾಸವನ್ನು ಎಂದೂ ಕೂಡ ವ್ಯರ್ಥ ಮಾಡುವುದಿಲ್ಲ, ಅಸತ್ಯ ಮಾಡುವುದಿಲ್ಲ. ಆ ವಿಶ್ವಾಸವನ್ನು ಯಾವಾಗಲೂ ಕೂಡ ರಕ್ಷಿಸುತ್ತಾ ಅವರನ್ನು ರಕ್ಷಿಸುವುದು, ತದ್ಮುಖಾಂತರ ವಿಶ್ವಾಸದ ರಕ್ಷಣೆಯನ್ನು ಕೂಡ ಮಾಡುತ್ತಾ ನಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ವಿಶೇಷವಾದಂತಹ ಸಾಧನೆಯನ್ನು ಮಾಡುವ ಅವಕಾಶವನ್ನು ಕಲ್ಪಿಸಿಕೊಡುತ್ತಿದ್ದಾನೆ ಸ್ವಾಮಿ. ಸಾಧನ ಶರೀರವಿದು ನೀದಯದಿ ಕೊಟ್ಟದ್ದು ಸಾಧಾರಣವಲ್ಲ ಸಾಧುಪ್ರಿಯನೇ. ಸಾಧುಪ್ರಿಯನಾದಂಥವನು, ಸಜ್ಜನರು ಅಂದರೆ ಬಹಳ ಇಷ್ಟ ಆ ಭಗವಂತನಿಗೆ. ಅಂತಹ ಆ ಸ್ವಾಮಿ ಸಜ್ಜನರಿಗೆಲ್ಲರಿಗೂ ಕೂಡ ವಿಶೇಷವಾದ ಅವಕಾಶವನ್ನು ಕಲ್ಪಿಸಿಕೊಟ್ಟಿದ್ದಾನೆ. ತನ್ನ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಅರ್ಚಕ ವರೇಣ್ಯರು ಮಂಗಳಕರವಾದ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಮಾಡಿ ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಮಾಂಗಲ್ಯದ ಸಮರ್ಪಣೆಯನ್ನು ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ವೀಕ್ಷಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಮಾಂಗಲ್ಯ ಧಾರಣ ಮುಹೂರ್ತ ಇದೋ ಸುಮುಹೂರ್ತ, ಎಲ್ಲರಿಗೆ ಆನಂದವನ್ನು ಉಂಟು ಮಾಡಲಿ. ರಮಾರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ, ಧರಾರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ. ಓಂ ಪ್ರಜಾಪತಿ ಸೋಮಕಂ ರಾಜಾನಮಸೃಜತ ತಂತ್ರಗೋ ವೇದ ಅನ್ವಸೃಜ್ಯಂತ ತಾನ್ ಹಸ್ತೆ ಕುರುತ ಅತಃ ಸೀತಾ ಸಾವಿತ್ರೇ ಮಾಂಗಲ್ಯಂ ತಂತುನಾನೇನ ಲೋಕರಕ್ಷಕ ಹೇತುನಾಂ ಕಂಠೇ ಬದ್ನಾಮಿ ಶಬಗೆ ರಕ್ಷಂತು ಶರದಾಂ ಶತಂ. ಶ್ರೀದೇವ್ಯೇ ನಮಃ. ಮಾಂಗಲ್ಯ ಧಾರಣಂ ಕರೋಮಿ. ॐ प्रजापतिः सोमकं राजानमसृजत तन्त्रगो वेद अन्वसृजन्त तान् हस्ते कुरुत अतः सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षकहेतूनां कण्ठे बध्नामि शुभगे रक्षन्तु शरदां शतं। भूदेव्यै नमः। माङ्गल्यधारणं करोमि। माङ्गल्यधारणमुहूर्तः मुहूर्तोऽस्त्विते भवन्तो महान्तो न गृह्णन्तो सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु। गोविंद गोविंद हरि गोविंद। దేవుడొక్కడే మాకు దిక్కుగాని, దేవుడొక్కడే మాకు దిక్కుగాని, కావనెవ్వరును లేరు కతలింతే కాని, దేవుడొక్కడే మాకు దిక్కుగాని, కావనెవ్వరును లేరు కతలింతే కాని, దేవుడొక్కడే మాకు దిక్కుగాని, దిక్కుగాని. గోవింద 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 గోవింద. పచ్చి ఒళ్ళు మోచితిమి పాపమెల్లా చేసితిమి, హెచ్చిన మీదటి శుద్ధులు ఏటివో కాని, పచ్చి ఒళ్ళు మోచితిమి పాపమెల్లా చేసితిమి, హెచ్చిన మీదటి శుద్ధులు ఏటివో కాని, రచనబడే మా గుట్టు రమణుల చేతబెట్టు. గోవింద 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 గోవింద. రచనబడే మా గుట్టు రమణుల చేతబెట్టు, అచ్చమై ఇందుకు పరిహరమేదు కాని. దేవుడొక్కడే మాకు దిక్కుగాని, కావనెవ్వరును లేరు కథలింతే కాని, దేవుడొక్కడే మాకు దిక్కుగాని, దిక్కుగాని. स्वाहा ओम भव स्वाहा ओम सव स्वाहा ओम भूर्भुवः स्वः स्वाहा। अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविता प्रासावे अस्य देवदेवस्य भगवतो नारायणस्य श्री श्रीनिवासस्वामिनः वैवाहिक महोत्सवकर्मणि औपासनाग्नौ लाजहोमं करिष्ये। अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविता प्रसवा इमान् लाजानामित्यभिघार्य। ॐ इमान् लाजान् नवपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यतां यन्नार्यवब्रूते अग्नौ लाजानवपन्ते दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातगो मम स्वाहा। ॐ इमां लाजान् नवपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यतां यन्नार्यवब्रूते अग्नौ लाजानवपन्ते दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातगो मम स्वाहा। ॐ इमान् राजान् नावपामि समृद्धिकरणान् मम तुभ्यं च संवननांस्तदग्निरनुमन्यताम् यन्नार्यवब्रूते अग्नौ लाजानवपन्ते दीर्घायुरस्तु मे पतिरेधन्तां ज्ञातगो मम स्वाहा। ॐ भूस्वाहा ॐ भुवस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा। अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविता प्रासादेः अस्य देवदेवस्य भगवतो नारायणगणेश श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवकर्मणि औपासनाग्नौ कृता लाजहोमान्ते स्वरमन्त्रतन्त्र श्रुतिविपर्यासा न्यूनातिरिक्त सर्वदोष प्रायश्चित्तार्थम् अतो देवादिषड्वैष्णवाहुतिर्होष्ये। अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवित प्रसवा। ॐ मतो देवा अवन्तु नो गतो विष्णुर्विचक्रमे पृथिव्या सप्तधामपि स्वाहा। इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य भागं सुरे स्वाहा। त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा। विष्णो कर्माणि पश्यत गतो व्रतानि पस्पसे इन्द्रस्य यज्ञः सखा स्वाहा। तद्विष्णो परमं पदकं सदा पश्यन्ति सुरगः दिवीव चक्षुरां ततग् स्वाहा। तद्विप्रासो विपञ्जवो जाग्रवागं सत्समिन्धते विष्णोर्यत्परमं पदग् स्वाहा। ॐ भूस्वाहा ॐ भुवस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा। अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविता प्रासावेः अस्य देवदेवस्य भगवतो नारायणगणेश श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवकर्मणि औपासनाग्नौ एतत् कर्म साद्गुण्यार्थम् उपरिष्टात् अन्तहोमं करिष्ये। अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवित प्रसवा। ॐ यतस्य कर्मणोत्यरेरचं यद्वा निरमिह कर्म अग्निष्टत्विष्टकृद्विद्वान् सर्वज्ञस्विष्टकं सहुतं करोति मे स्वाहा। अग्निगे स्विष्टकृते सहुतहुताहुतेनां कामानागं समर्दयित्रे स्वाहा। अग्नये स्वाहा अग्नये एन्नादाय स्वाहा अग्नयेन्नपतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं देवतमविश्वे स्वाहा। अग्नये स्विष्टकृते स्वाहा वास्तुपते नमो वास्तुपतये स्वाहा। यन्म आत्मनो मिन्दा भूतगतिस्तत्पुनराः जातवेदाभिचर्षणि स्वाहा। पुनरग्निश्चक्षुरदान् पुनरिन्द्रो बृहस्पतिः पुनर्मेऽश्विनायनं चक्षुरदत्तमक्षो स्वाहा। इष्टेभ्यः स्वाहा वषडनिष्टेभ्यः स्वाहा भेषजं स्वाहा निष्कृत्यै स्वाहा दौराद्यै स्वाहा देवीभ्यः स्वाहा तनुभ्यः स्वाहा वृद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा। तेजोमयि देहि स्वाहा। यमस्य धीमहि मृत्योर्मे वहि स्वाहा। सूर्यस्य धीमहि चक्षुर्मे वहि स्वाहा। सोमस्य धीमहि चित्तं मे वहि स्वाहा। वायोर्धीमहि प्राणान्मे वहि स्वाहा। ब्रह्मणोर्धीमहि बुद्धिर्मे पाहि स्वाहा। अग्निर्भुक्तः स्वाहा वेदिर्भुक्तः स्वाहा देवर्भुक्तः स्वाहा पृथिवीर्भुक्तः स्वाहा ओषधि वनस्पति गन्धर्वां सरसश्चैव भुक्तः स्वाहा। अग्निजन्नः स्वाहा वेदिर्जन्नः स्वाहा देवर्जन्नः स्वाहा पृथिवीर्जन्नः स्वाहा ओषधि वनस्पति गन्धर्वां सरसश्चैव जन्नः स्वाहा। समन्तां बर्हिरहविषाकृतेन समादित्यैर्वसुभिः समृद्भिः। ॐ सप्तते अग्नि समितः सप्तजिह्वा सप्तऋषिः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्मा यजन्ते सप्तयोनिरापृणस्वाकृतेन स्वाहा। पूर्णाहुति उत्तमान्ते आद्यशेषम् इन्द्राय जुहोमि स्वाहा। आद्यशेषम् इन्द्राय जुहोमि स्वाहा। पूर्णाहुति मुहूर्तस्मुहूर्तोऽस्विते भवन्तो महान्तो न गृह्णन्तो। अग्निस्तृप्यतो वेदिस्तृप्यतो द्यौस्तृप्यतो पृथिवीतृप्यतो ब्रह्माद्यास्तृप्यन्ताम् ओषधि वनस्पति गन्धर्वांसरसश्चैव स्तृप्यन्ताम्। अदितेन्वमग्रस्ताः अनुमतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसवितां प्रासावे पवित्रमसि पवित्रं मे भूयात् स्वाहा। पूर्णमसि पूर्णं मे भूयात् स्वाहा। अक्षितमक्षित्यै पश्चिमत परिधिमपनगा दक्षिणत परिधिमपनगा उत्तरत परिधिमपनगा पश्चिमतो विष्णु सदनमसे दक्षिणतो विष्णु सदनमसे। उत्तरतो विष्णो सदनमसि प्राच्यां विष्णो सदनमसि ग्रन्थिं विसृज्य अग्निप्रोक्ष आप्यायन्तामापवोर्षदयो मरतां प्रशतयस्तदिवं गच्छ ततो नो दृष्टिमेरय स्वाहा। शुद्ध्यन्तां देवसदनकं शुद्ध्यन्तां देवसदनकं भूतिस्मातेति भस्ममालिप्य भूतिस्माते लभते नित्यं सर्वयज्ञकृतं भवेत्। अग्निमारुतयोर्भूतिः आदित्यः सोमो नमः। त्रयायुषं जमदग्ने कश्यपस्सत्रगायुषं यद्देवानां त्रयायुषं तन्मे अस्तु त्रयायुषं। दीर्घायुत्वाय बलाय शताय शतं च वर्चसे त्रयायुषम्। आपोहिष्ठामयो ॐ च मेश्वरश्च मे यज्ञो वचते नमश्च यत्ते न्यूनं तस्मै ते उपयत्ते तिरिक्तं तस्मै ते नमः। बालकृतं वा चरितं वा सत्यहीनं वा पुष्पहीनं वा होतृहीनं वा वषडर्धहारमुपाग्निके जातवेदसे भगवान् प्रज्वलित ॐ नमः। मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुताशना यत्हुतं तु मया देव परिपूर्णं तदस्तु ते। प्रायश्चित्तानशेषानि होमकर्मात्मकानि वै तानि शेषानशेषाणां कृष्णानुस्मरणं पदं। कागेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ब्रह्मणे नमः सोमाय नमः। पुनः पाद्यर्घ्याचमनीयं समर्पयामि। ब्रह्मणे नमः सोमाय नमः। यथा सकं यथास्थानं प्रतिष्ठापयामि। शोभनार्थं क्षेमाय पुनरागमनाय च। विघ्नेश्वराय नमः। यज्ञेश्वराय नमः। गुडोपहारं निवेदयामि। यज्ञेश्वराय नमः। आद्यशेषं समर्पयामि। तत्सब्रह्मार्पणमस्तु। सर्वं श्रीभो नीलासमेत श्री श्रीनिवासार्पणमस्तु। ಹರೇ ಶ್ರೀನಿವಾಸ, ಸಪ್ತಗಿರಿವಾಸ, ಶ್ರೀ ವೆಂಕಟೇಶ ಗೋವಿಂದ ಗೋವಿಂದ. ಅಖಿಲಾಂಡ ಕೋಟಿ ಬ್ರಹ್ಮಾಂಡ ನಾಯಕನ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. ಕ್ಷೇತ್ರ ತಿರುಮಲ ಕ್ಷೇತ್ರ ಅಗ್ನಿದೇವರಿಗೆ ಲಾಜಹೋಮವನ್ನು ಮಾಡಿ ನೈವೇದ್ಯವನ್ನು ಕೊಟ್ಟು ತದನಂತರ ಪೂರ್ಣಾಹುತಿಯನ್ನು ಸಮರ್ಪಿಸಿ ಸರ್ವಂ ಶ್ರೀ ಶ್ರೀನಿವಾಸಾರ್ಪಣಮಸ್ತು, ಸರ್ವಂ ಶ್ರೀ ಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು ಎಂಬುದಾಗಿ ಸಕಲವನ್ನು ಕೂಡ ಭಗವಂತನಲ್ಲಿ ಅರ್ಪಿಸಿ ಕರ್ಮದ ಶುದ್ಧತೆಯನ್ನು ಸಂಪಾದನೆ ಮಾಡಿದ್ದಾರೆ. ಕರ್ಮಶುದ್ಧಿ ಮದರ್ಪಣಂ ಎಂಬುದಾಗಿ ತಿಳಿಸಿದಂತೆ ಆ ಭಗವಂತನಿಗೆ ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ಸಕಲವನ್ನು ಕೂಡ ಅರ್ಪಿಸಿ ಜಗದೊಡೆಯನ ಪರಮಾನುಗ್ರಹಕ್ಕೆ ಭಕ್ತರನ್ನೆಲ್ಲರನ್ನು ಕೂಡ ಪಾತ್ರರನ್ನಾಗಿ ಮಾಡ್ತಾ ಇರುವಂತಹದ್ದು. ಇಂತಹ ಸರ್ವಶ್ರೇಷ್ಠವಾಗಿರತಕ್ಕಂತಹ ನಮ್ಮೆಲ್ಲರ ಆನಂದಕ್ಕೆ ಕಾರಣೀಭೂತವಾಗಿರತಕ್ಕಂತಹ ಉತ್ಸವ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದ ಪ್ರತ್ಯಕ್ಷ ಪ್ರಸಾರವನ್ನು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿವಾಹಿನಿಯವರು ಬಹಳ ಸೌಹಾರ್ದತೆಯಿಂದ ನಮ್ಮೆಲ್ಲರೊಂದಿಗೆ ಹಂಚಿಕೊಳ್ಳುತ್ತಿದ್ದಾರೆ. ನಾವು ಕೂಡ ನಮ್ಮ ಬಂಧು ಬಾಂಧವರಿಂದ ಕೂಡಿದಂಥವರಾಗಿ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಂಡು ಅವರನ್ನು ಪಾಲ್ಗೊಳ್ಳುವಂತೆ ಮಾಡಿ ನಮ್ಮ ಕರ್ತವ್ಯವನ್ನು ನಾವು ನಿಭಾಯಿಸೋಣ. ಸ್ವಾಮಿಯ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಲೋಕಕ್ಕೆ ಕಲ್ಯಾಣವನ್ನು ಉಂಟು ಮಾಡಲಿಕ್ಕಾಗಿ ಜ್ಞಾನಿಗಳು ಋಷಿಮುನಿಗಳು ಕಂಡುಹಿಡಿದಿರತಕ್ಕಂತಹ ಭೃಗು ಅತ್ರಿ ಮರೀಚಿ ಮೊದಲಾದಂತಹ ಮಹಾನುಭಾವರು ಹಾಕಿಕೊಟ್ಟಿರ್ತಕ್ಕಂತಹ ಮಾರ್ಗ. ಆ ಮಾರ್ಗವನ್ನೇ ಅನುಸರಿಸುತ್ತಾ ಸ್ವಾಮಿಯ ಅನೇಕ ಉತ್ಸವಗಳನ್ನು ಆಚರಿಸುವಂತಹದ್ದು, ಅದರಲ್ಲಿಯೂ ಕೂಡ ವಿಶೇಷವಾಗಿ ಕಲ್ಯಾಣ ಚಕ್ರವರ್ತಿಗೆ ನಡೆಸುವಂತಹ ಕಾರ್ಯಕ್ರಮ ಈ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ. ಅದರಲ್ಲಿ ಆಲಯ ಸಂಪ್ರದಾಯದಂತೆ ಶ್ರೀ ವೈಷ್ಣವ ಸಂಪ್ರದಾಯಕ್ಕೆ ಸಂಬಂಧಪಟ್ಟಂತಹ ವಾರಣ ಮಾಯರೆಂಬುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ಕೂಡ ಅರ್ಚಕ ವರೇಣ್ಯರು ಅನ್ನಮಾಚಾರ ವಂಶಸ್ಥರು ಎದುರು ಬದರಾಗಿ ಕುಳಿತುಕೊಂಡು ಎರಡು ತೆಂಗಿನ ಕಾಯಿಗಳನ್ನು ಉರುಳಿಸಿಕೊಳ್ಳುವುದರ ಮುಖಾಂತರ ಪೂರ್ಣಗೊಳಿಸಿದ್ದಾರೆ. ಮಾಲಾ ಪರಿವರ್ತನೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ವೀಕ್ಷಿಸುತ್ತಿದ್ದೇವೆ. ಸ್ವಾಮಿಯ ಕೊರಳನ್ನು ಅಲಂಕರಿಸಿದಂತಹ ಗಜಮಾಲೆಯನ್ನು ಅರ್ಚಕ ವರೇಣ್ಯರು ಶ್ರೀದೇವಿ ಅಮ್ಮನವರ ಕೊರಳಿಗೆ ಅರ್ಪಿಸಿ ತಾಯಿಯನ್ನು ನಮಿಸಿ ಅದನ್ನು ಸ್ವಾಮಿಗೆ ಸಮರ್ಪಿಸಿ ಪುನಃ ಅದನ್ನು ಭೂದೇವಿಗೆ ಅರ್ಪಿಸಿ ಈಗ ಪುನಃ ಶ್ರೀನಿವಾಸ ದೇವರ ಕೊರಳಿಗೆ ಅರ್ಪಿಸುತ್ತಿದ್ದಾರೆ. ಸ್ವಾಮಿಯ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಪಾದಪದ್ಮಗಳನ್ನು ನಮಿಸುತ್ತಾ ಅರ್ಚಕ ವರೇಣ್ಯರು ವಿಶೇಷವಾದ ರೀತಿಯಿಂದ ಸ್ವಾಮಿಯ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮವನ್ನು, ಅದರಲ್ಲಿಯೂ ಕೂಡ ಮಾಲಾ ಪರಿವರ್ತನೆ ಅನ್ನುವಂತಹ ಕೈಂಕರ್ಯವನ್ನು ಪೂರ್ಣಗೊಳಿಸುತ್ತಿದ್ದಾರೆ. ಮಾಲಾ ಪರಿವರ್ತನೆಯ ನಂತರದಲ್ಲಿ ಬಿಡಿಯ ಸಿಂಹಾಸನದಲ್ಲಿರುವಂತಹ ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಅಮ್ಮನವರು ಸ್ವಾಮಿಯ ಅಕ್ಕಪಕ್ಕದಲ್ಲಿಯೇ ವಿರಾಜಿಸುತ್ತಾ ಭಕ್ತರಾದ ನಮ್ಮೆಲ್ಲರಿಗೆ ದಿವ್ಯವಾದ ದರ್ಶನ ಭಾಗ್ಯವನ್ನು ಕಲ್ಪಿಸಿಕೊಡ್ತಾರೆ. ಶ್ರೀದೇವಿ ಭೂದೇವಿ ಸಹಿತನಾದ ಜಗದೊಡೆಯನನ್ನು ನೋಡಿದ ಭಕ್ತರು ಬಹಳ ಭಕ್ತಿಯಿಂದ ಕೈಗಳನ್ನು ಮೇಲೆತ್ತಿ ನಮಿಸುತ್ತಾ ಚಪ್ಪಾಳೆಯನ್ನು ತಟ್ಟುತ್ತಾ ಸಪ್ತಗಿರಿವಾಸ ಶ್ರೀ ಶ್ರೀನಿವಾಸ ಶ್ರೀ ವೆಂಕಟೇಶ ಗೋವಿಂದ ಗೋವಿಂದ ಎಂಬುದಾಗಿ ಗೋವಿಂದನ ನಾಮಸ್ಮರಣೆಯನ್ನು ಮಾಡ್ತಾ ಆನಂದವನ್ನು ಅಭಿವ್ಯಕ್ತಗೊಳಿಸ್ತಾರೆ. ತದನಂತರ ಕರ್ಪೂರ ನೀರಾಜನದ ಸಮರ್ಪಣೆ ಸಹಾಯ ಮಾಡಿದಂತಹ ಅರ್ಚಕರಿಗೆ ಸನ್ಮಾನ ಮಾಡುವುದರೊಂದಿಗೆ ಕಾರ್ಯಕ್ರಮ ಪರಿಸಮಾಪ್ತಿ ಆಗ್ತದೆ. ಸರ್ವೇ ಜನ ಸುಖಿನೋ ಭವಂತು, ಸಮಸ್ತ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು. ಇದು ಈಗ ಅಕ್ಷತಾರೋಪಣ ಕಾರ್ಯಕ್ರಮ ವೀಕ್ಷಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి